अतः कीलकम् अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टोच्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशतपाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच ॐ विशुद्धाज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीय मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं चाप्यतत्परः सिद्ध्यान्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यते न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना चाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यापि सिद्ध्यन्ति लोकशङ्कामिमाहरः कृत्वा निमन्त्रयामास सर्वमेवामिदं शुभं स्तोत्रं वै चण्डिकायास्तो तच्चागुप्तं चकारसः समाप्तिर्न च पुण्यस्य तां यथा वह्नियन्त्रणा सोऽपि क्षेममाप्नोति सर्वमेवं न संशयः कृष्णायां चतुर्दश्यामष्टाम्या वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्खिलामिधायैना नित्यं जपति संस्फुटम् सा सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैव प्रणतस्तस्य भयं क्वापीह जायते नापदं मृत्युवंशय्यादि कृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीदानुकुर्वाणो भविष्यति ततो ज्ञात्यैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते लललाजने तत्सर्वं तत्प्रसादेन तेन चाप्यमिदं शुभं शनैस्तु चाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तद् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सा न किञ्चनैः शत्रुहानिः परो मोक्षस्तूयते सा न किञ्चनैः स्वस्तु ॐ स्वस्ति श्रीदेव्यः कीलकास्तोत्रं श्रीजगदम्बार्पणमस्तु हरिः ॐ सप्तशतीन्यासः प्रथममध्यमचरित्राणां ब्रह्मा विष्णु रुद्रार्षयः श्रीमहाकालीमहालक्ष्म्यः सरस्वत्यो देवताः गायत्रीष्णेगनिष्ठुं छन्दांसि नन्दाशाकम्भरी भीमाः शक्तयः रक्तादन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायुसूर्यस्तत्त्वानि ऋग्यशः सामवेदध्यानानि सकलकामानसिद्धये श्रीमहाकालीमहालक्ष्मी महासरस्वती देवता प्रीत्यर्थे जपे विनियोगः ॐ खड्गिने शूलिने घोरागदिने चक्रिणे तथा शङ्खने चापिने बाणाभुषुण्डी परिघायुधा अङ्गुष्ठाभ्यां नमः ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके गण्ठास्वनेन नः पाहि चाप्याज्यानिस्वनेन च तर्जनीभ्यां नमः ॐ प्राचारक्ष प्रतेचाञ्चण्डिके रक्षजन् दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य तथेश्वरी मध्यमाभ्यां नमः ॐ सौम्यानि यानि रूपाणि त्रैलोक्या विचरन्ति ते यानि चाद्यन्तघोराणि तैरक्षास्मास्तथा भुवम् अनामिकाभ्यां नमः ओ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः ओ सर्वस्वरूपे सर्वेश सर्वशक्तिसमन्वित भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते करतलकरपृष्ठाभ्यां नमः ॐ एवं हृदयान्यासः ओ खड्गिने शूलिने घोरागदिने चक्रिणे तथा शङ्खिने चापिने बाणाभुषुण्डे परिघायुधा हृदयाय नमः ॐ
ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चाप्यज्जानिस्वनेन च शिरसे स्वाहा ॐ प्राच्या रक्ष प्रतीचाञ्च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी शिखायै वषट् ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चान्त्यन्तघोराणि ते रक्षात्मास्तथा भुवं कवचायम् ॐ खड्गाशूलगदादीनि यानि चास्त्राणि त्र्यम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वौषट् ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते अस्त्राय फट् अताध्यानम् विद्युत्तामः समप्रभा मृगपतिस्कन्धस्थिता भीषणा कन्याभिः करबलखेटविलसद्धस्ता वीरासेविता हस्ते चक्रगदा शिखेटविशिखाशापङ्गुणा तर्जनी बिभ्राणा मनलात्मिका शशिधरा दुर्गां त्रिनेत्रा भजे ॐ अथ श्रीदुर्गा सप्तशती प्रथमोऽध्यायः।